ॐ ब्रह्मवास त्वं श्वः त्वं स्वदः त्वं हीवशतकारशरत्मिकः सुधातमक्षरे नित्वे त्रिधतमत्रात्मिका स्थितः अर्धमत्रा स्थिता नीत्वा यानुसर्गा विशेषतः तमेव सातक सावित्री त्वं देव जननी परः तयैव दर्जति सर्वं तयैतत्सृजति जगत् तयैतत् फलति देवी तमश्यन्ते स सर्वदा विसृष्टो सृष्टिरूपा स्थितिरूपा सपालने तथा संहोतिरूपन्ते जगद्वश्य जगन्मयी महाविद्या महामाया महामेधा महास्मृति महामोह च भवेति महादेवी महेश्वरी प्रकृतिस्थं हि सर्वस्य गुणत्रय विभागिनी कालरात्रि महारात्रि मोहरात्रि सदारुणः त्वं स्पृष्टमीश्वरी त्वं हृष्टं गुर्दिवरलक्षण लज्जा पुष्टि तथा तुष्टि तं शान्ति शान्तिरेव सा खर्गिनी सुनी घोरा गदिनी सकरिणी तथा शङ्खिनी शपिनी बाला भूषणिनी पुर्यायुधा शैवेभ शैवतरा शेषा त्रिदेव सुन्दरी परा परानंग परमा तमेव परमेश्वरी। जय सर्गगते देवी कालरात्रि नमस्तुते। जयन्ती मङ्गला काली भद्रकाली कपालिनी दुर्गा शिवक्षमा धात्री स्वाहा स्वधा नमस्तुते। मधुकैटव विध्वंसि विधात्री वरदे नमः। रूपं देहि जयं देहि यशो देहि दिशो जहि। महिषासुरनिर्नाशि विधात्री वरदे नमः। रूपं देहि जयं देहि यशो देहि दिशो जहि। धूम्रनेत्रवधे देवी धर्मकामर्थदायिनि रूपं देहि जयं देहि यशो देहि दिशो जहि। रक्तबीजवधे देवी चण्डमुण्डविनाशिनि रूपं देहि जयं देहि यशो देहि दिशो जहि। निशुम्भाशुम्भनिर्नाशि त्रैलोक्यशुभदे नमः। रूपं देहि जयं देहि यशो देहि दिशो जहि। वन्दित्राङ्घ्रियुगे देवी सर्वसौभाग्यदायिनि रूपं देहि जयं देहि यशो देहि दिशो जहि। कोशिन्दर्पशरीते सर्वशत्रुविनाशिनि रूपं देहि जयं देहि यशो देहि दिशो जहि। नत्रिभ्य सर्वदा भक्ता सापर्णे दूरितापहे रूपं देहि जयं देहि यशो देहि दिशो जहि। स्तवद्भो भक्तिपूर्वं त्वं सन्धिके व्याधिनाशिनि रूपं देहि जयं देहि यशो देहि दिशो जहि। सन्धिके सततं युद्धे जयन्ती पापनाशिनि रूपं देहि जयं देहि यशो देहि दिशो जहि। देहि सौभाग्यमारोग्यं देहि देवि परम सुखं रूपं देहि जयं देहि यशो देहि दिशो जहि। विदेहि देवि कल्याणं विदेहि विपुलं श्रियं रूपं देहि जयं देहि यशो देहि दिशो जहि। विदेहि दिशतं नाशं विदेहि बलं स्वकहे रूपं देहि जयं देहि यशो देहि दिशो जहि। सुरासुरशिरोरत्न निघृष्ट शरणं भुजे रूपं देहि जयं देहि यशो देहि दिशो जहि। विद्यावन्तं यशस्वन्तं लक्ष्मीवन्तं स्वं कुरु रूपं देहि जयं देहि यशो देहि दिशो जहि। देवी प्रसन्न दुर्दन्न दैत्यदर्प निषूदिनि रूपं देहि जयं देहि यशो देहि दिशो जहि। प्रसन्न दैत्यदर्पघ्ने सन्धिके प्रणताय मे रूपं देहि जयं देहि यशो देहि दिशो जहि। चतुर्भुजे चतुर्वक्त्र संस्तुत्रे परमेश्वरि रूपं देहि जयं देहि यशो देहि दिशो जहि कृष्णेन संस्तुते देवी ससद्भक्ता सदाम्बिके रूपं देहि जयं देहि यशो देहि दिशो जहि हिमाचलसुतानाथ संस्तुत्रे परमेश्वरि रूपं देहि जयं देहि यशो देहि दिशो जहि इन्द्राणी पतिसद्भाव पूजिते परमेश्वरि रूपं देहि जयं देहि यशो देहि दिशु जहि देवी भक्तजनत्वाम दत्तानन्दोदय अम्बिके रूपं देहि जयं देहि यशो देहि दिशु जहि हर्यं मनोरमं देहि मनोवृत्तानुसारिणि रूपं देहि जयं देहि यशो देहि दिशु जहि तारिणि दुर्ग संसार सागरस्य सदुर्भवे रूपं देहि जयं देहि यशो देहि दिशु जहि इदं स्तोत्रं पठित्वा तु महास्तोत्रं पठेन्वरः सप्तशतीं समारब्ध वरमाप्नोति दुर्लभम्। ॐ यद्गुज्जं परमं लोके सर्वरक्षाकरं दिनं यन्न कस्यचिदाख्यातं तन्मे ब्रूहि पितामह। ॐ ब्रह्मोवासः अस्ति गुज्जतमं विप्र सर्वभूतोपकारकं दिव्यास्तु कवसं पुण्यं तच्छृणुष्व महामुनि। पाठामं शैलपुत्रीति द्वितीयं ब्रह्मचारिणि तृतीयं स्कन्दघण्टेति कुष्माण्डेति चतुर्थकं पञ्चमं स्कन्दमातेति षष्ठं कात्यायनी तथा सप्तमं कालरात्रीति महागौरीति साष्टमं नवमं सिद्धिदात्री सा नवदुर्गा प्रकीर्तितः। उक्तान्येतानि नामानि ब्रह्मणैव महात्मना अग्निना दह्यमानास्तु शत्रुमध्यगतारणे विषमे दुर्गमे चैव भयार्ता शरणं गतः न तेषां जायते किञ्चित् शुभं रणसङ्कटे न आपदं तस्य पश्यामि सुख दुःख भयं त्वं हि। यैस्तो भक्ता स्मृता नित्यं तेषां वृद्धिः प्रजायते ये त्वां स्मरन्ति देवेशि रक्षसि तां न संशयः। प्रेतसंस्था तु चामुण्डा वाराही महिषासना ऐन्द्री गज समारूढा वैष्णवी गरुडासना नारसिंही महावीर्या शिवदूती महाबला माहेश्वरी वृषारूढा कौमारी शिखिवाहना लक्ष्मी पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपा धरा देवी ईश्वरी वृषवाहना ब्राह्मी हंस समारूढा सर्वाभरण भूषिता इत्वेता मातरः सर्वा सर्वयोग समन्विता नानाभरण शोभज्ञा नानारत्नोपशोभितः षष्ठस्वामुक्तिकैः सर्वा दिव्यहार प्रलम्बिते इन्द्रनीलै पद्मरागै सुशोभनै दृश्यन्ते रथमारूढा दिव्यक्रोध समाकुलाः शङ्खं चक्रं गदां शक्तिं हलं शूलायुधं खड्गं तोमरं चैव परशुं पाशमेव च कुन्तायुधं सखड्गं च शार्ङ्गमायुधमुत्तमं दैत्यानां देहनाशाय भक्तानामभयाय च। धारयन्त्यायुधानि त्वं देवानां सहिताय वै नमस्तेऽस्तु महारौद्रे महाघोर पराक्रमे महाबले महोत्साहे महामाय विनाशिनि त्राहि मां देवि दुष्प्रेक्ष शत्रूणां भयवर्धिनि तत्संरक्षेतु मामन्द्रि। आग्नेय्याम् अग्निदेवता दक्षिणे चैव वाराही नैऋत्यां खड्गधारिणी प्रदिशां वारुणी रक्षेत् वायव्यां वायुदेवता उदिशां पातु कुबेरी ईशान्यां शूलधारिणी ऊर्ध्वं ब्राह्मी स मां रक्षेत् पश्चात् वैष्णवी तथा एवं दश दिक्षु रक्षेत् चामुण्डा सिंहवाहना जया मामग्रतः पातु विजया पातु पृष्ठतः पूजिता वामपार्श्वे तु दक्षिणे सा अपराजिता शिखां मे द्युतिनी रक्षेत्। उमं वृद्धि व्यवस्थितः मालधारी ललाटे स भ्रूगुरुमध्ये यशस्विनी नेत्रोयुषित्नेत्रा स यामगन्ता तु पार्श्वके त्रिनेत्रा स त्रिशूलेन भ्रूगुरुमध्ये सा सनदिका शङ्खिनी चक्षुषुर्मध्ये श्रोत्रयुद्वादरवासिनी कपालौ कलिकरक्षे कर्णमूले तु शङ्करी नासिकायं सुगन्धा स उत्तर उष्ठे स सरसिका अधरे संभृता सेवा जीवायन सा सरस्वती दन्तां रक्षतु कौमारी कण्ठमध्ये तु सनदिका घण्टिकां चित्रघण्टा स महामया स्वतालुके कामक्षा शिवकं रक्षित वासं मे सर्वमङ्गला ग्रीवायं भद्रकाली स पृष्ठवंशे धनुर्धरि नीलग्रीवा बहि कण्ठे नलिकं नलकूबरि स्कन्धयो खर्गिनी रक्षित बाहु मे वज्रधारिणी हस्तयोर्दन्दिनी रक्षित अम्बिका सङ्गुलीशुषा नक्षं शूलेश्वरी रक्षिं कोशौ रक्षिं नरेश्वरी स्तनौ रक्षित महादेवी मानः शोका विनाशिनी हृदये ललिता देवी उदरे शूलधारिणी नाभौ स कामिनी रक्षित गुज्जं गुज्जेश्वरी स्वथा मेधं रक्षतु दुर्गन्धा पायुं मे गुज्जवासिनी कैत्तं भगवती रक्षित ऊरु मे मेघवाहना जङ्घे महाबला रक्षित जानु माधवनायिका गुल्पयोर्नानरसिंही स्वा पादपृष्ठे तु कौशिकी पादाङ्गुली श्रीधरी स्वा तलं पातालवासिनी नखां दंष्ट्राकराली स रुद्रकेशिनी रोमाकुपेषु कौमारी तस्तं योगेश्वरी तथा तमं सामान्यस्ति मेदंशिषि मन्त्राणि कालरत्रि सा पित्तं सा मुकुटेश्वरी पद्मावोति पद्मा जलामुखी ज्वालं विद्या सर्वसन्धिषु शुक्रं ब्रह्माणि मे रक्षित सायं शक्रेश्वरी तथा अहङ्कारं मनोर्बुद्धिं रक्षन् मे धर्मधारिणी प्राणाः प्राणो तथा ज्ञानम् उदानन् सह समानकम् वज्रहस्ता समीरक्षित प्राणन् कल्याण शोभना रसे रूपे सगन्धे सा शब्दे स्पर्शे च योगिनी सत्तंग रजः तमस्वैव रक्षिं नारायणी सदा आयु रक्षतु वाराहि धर्मं रक्षतु पार्वती यशः कीर्तिं च लक्ष्मीं च सदा रक्षतु वैष्णवी गोत्रम् इन्द्राणि मे रक्षित पोषं रक्षे स सनदिका पुत्रान् रक्षिन् महालक्ष्मी अर्जं रक्षतु भैरवी दानेश्वरि धनं रक्षित कौमारी कन्यकां तथा मार्गं चमक्षरी रक्षित विजया सर्वथा स्थिता रक्षाहीनं च यत्स्थानं वर्जितं कवसेन तु तत्सर्वं रक्ष मे देवी दुर्गे दुर्गापहारिणि सर्वरक्षाङ्करं पिन्नं कवचं सर्वदा जपेत् इदं रहस्यं विप्रसे भक्त्या तव मयोदितं दिव्यास्तु कवसेन रक्षिततनुसुधि पादमेकानगस्वेतु यदि श्वेतु भवत्मना कवसेनावृतो नित्यं यत्र शत्रावतिष्ठते तत्र तथार्थलाभः स्यात् विजयः सर्वकालिकः यं यं चिन्तयति कामं त्वं तमाप्नोति लीलया परम और्षज्य अतुलं प्राप्नुत विकलपुमान् निर्भयो जायते मत्त सङ्ग्रामेश्च पराजितः त्रैलोक्ये तु भवेत् पूज्य कवसेनावृत पुमान् इदं तु दिव्या कवचं देवानामपि दुर्लभं य प्रथित प्रजतो नित्यं त्रिसन्ध्यं श्रद्धयान्वित देवी वश्या भवेस्तस्य त्रैलोक्ये सा पराजित जीवेत् वर्षनाथं साग्र मृत्यु विवर्जितः नश्यन्ति व्याधयः सर्वे लूता विस्फुटकादयः स्थावरं जङ्गमं वापि कृत्रिमं वापि यत् विषम् अभिसारीणि सर्वाणि मन्त्र यन्त्राणि भूतले भूसरा खेसरा सेव कुजलस्सु प्रदेशजा सहजा कुलिका माला डाकिनी साखिनी तथा अन्तरिक्ष सरायोरा डाकिनी स महारवः ग्रह भूत पिशाचस्य यक्ष गन्धर्व राक्षसा। ब्रह्म राक्षस बेतालः कुष्माण्डा भैरवादयः नश्यन्ति दशनस्तस्य कवसेना वितुह्य मान्नति भवेद्रज्ञ स्तेजो वृद्धि परा भवेत् यशो वृद्धि भवेत् पुंस्वां प्रीति वृद्धि सजायते तस्माज्जपिं सदा वकेता कवसं तमदामुनि यपिं सप्तशती सन्धिं क्रीता कवसमादितः निर्विघ्नेन भवे सिद्धि सन्धि जप समुद्भवा यावद्भूमण्डलं दत्त्वी सशैलवरकाननं तावत् तिष्ठन्ति मेदिन्यां जपकर्तुः सन्तुति देहान्ते परमं स्थानं यत्सुरैरपि दुर्लभम् सम्प्राप्नोति मनुष्यासु महामाया प्रसादता तत्र गच्छति भक्तसु पुनरागमनं नहि लभते परमं स्थानं शिवेन समतां व्रजेत्।